तत्पश्चात जो है गंगा पूजन के लिए कर्म पात्र में जो है गंगा जल की कुछ बूंदें डालें और उसके बाद जो है मत्स्य मुद्रा दर्शा करके ओम उद्धारस्य यो विग्रह यो नित्यं पवित्रकाशिनी तस्यै श्रीत्रिपथागामिनी गंगायः जलबिन्दवः कर्मपात्रे प्रवेशयन्तु, कर्मपात्रे प्रवेशयन्तु। तत्पश्चात उत्तर से जो है दक्षिण की तरह आलोडन करना है। तत्पश्चात फिर से एक बार इसको जो है ओम उद्धारस्य यो विग्रह यो नित्यं पवित्रकाशिनी तस्यै श्री त्रिपथागामिनी गंगायः जलबिन्दवः कर्मपात्रे प्रवेशयन्तु। ॐ गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेस्मिन् सन्निधिं कुरु। तत्पश्चात जो है पंचांग पूजन होगा इसमें। ॐ सर्वांगेषु स्नानीयं जलं समर्पयामि भागीरथी गंगादेव्यै नमो नमः। हस्तयोरर्घ्यं समर्पयामि गंगायै नमः। गन्धं विलेपयामि गंगायै नमः। अक्षतानायुञ्जयामि गंगायै नमः। पुष्पम् अर्पयामि गंगायै नमः। धूपा माघ्रापयामि गंगायै नमः। धूपमाघ्रापयामि गंगायै नमः। दीपं दर्शयामि गंगायै नमः। नैवेद्यं निवेदयामि गंगायै नमः। द्रव्यदक्षिणां समर्पयामि गंगायै नमः। तत्पश्चात जो है कर्म पात्र में जो मौली बांधने का है मंत्र। श्रुतिः प्रमाणं स्मृत्याः प्रमाणं पुराणमप्यत्र परं प्रमाणं यत्रास्ति गंगा यमुनः प्रमाणं स तीर्थो राजा जयति प्रयागः। तत्पश्चात जो है गंगा जी का ध्यान करना है। ओम ध्येया ध्येया गंगा श्वेतरूपा त्रिनेतरा वरदा शुभा अभया पद्महस्ता च पीयूषा घटपाणिका चतुर्भुजा दिव्यरूपा वसन्ते मकरे शुचौ नानालङ्कारभूषाढ्यया स्फुरत्समेरामुखम्बुजा। ध्यानार्थे पुष्पं समर्पयामि श्री गंगादेव्यै चरणकमलाभ्यां नमो नमः।